श्री गणेश अथर्व शीर्ष श्री गणेश उपासक या अथर्व शीर्षाचे रोज एकवीस पाठ करतात ओम नमस्ते पासून वरद मूर्तयन महा येथपर्यंत एक पाठ होतो पुढची फलश्रुती फक्त एकदा वाचावी श्री गणेश अथर्व शीर्ष म्हणताना श्री गणेश मूर्तीवर अभिषेक चालू ठेवावा विशेष संकट काळात दहा दिवसात संकल्पयुक्त एक हजार पाठ पूर्ण करावेत त्याचे पाठ विद्यार्थ्यांनी रोज केल्यास त्यांच्या स्मरणशक्तीत व बुद्धिमत्तेत विलक्षण वाढ होते असा अनुभव आहे गणेश अथर्व शीर्ष ऐकण्याआधी माझी सगळ्यांना विनंती आहे की आराध्य चॅनलला सबस्क्राईब करा व्हिडिओला लाईक आणि शेअर करा आणि व्हिडिओखाली गणपती बाप्पा मोहर या अशी कमेंट नक्की करा हरि ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हरतासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वचमि सत्यं वचमि अवत्त्वं माम् अवक्तारं अवश्रोतारं अवदातारं अवधातारं अवानूचानम अवश्यशम अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्ममयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि

त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरों गणादिं पूर्वमुच्चार्यवर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपं अनुस्वारशान्त्यरूपं बिन्दुरुक्तररूपं नादःसन्धानं संहितासन्धिः सन्धिः सैषा गणेशविद्या गणकऋषिः निच्छृद्गायत्री छन्दः गणपतिर्देवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारिणम् रदञ्चवरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतञ्च सृष्ट्यादौ प्रकृतेः पुरुषात्परम् एवं ध्यायति यो नित्यं सयोगी योगिनां वरः नमो व्रातपतये नमो गणपतये नम प्रमथपत नमस्ते अस्तु अस्त लंबोदराईकदंताय विघ्ननाशिने शिवसूताय श्रीवरदमूर्त नम एदर्वशीर्षंोधीते स ब्रह्म भूयाय कल्पते सर्व्न बाध्यते सर्वतुखते स पंचम पापा प्रमुच्य सायम धीयानो दिवस पापम नाशयति प्रातरधियानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्राधियानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदमथर्वशीर्षमशिष्याय न देयं यो यदि मोहाद्दास्यति स पापीयान् भवति सहस्रावर्तनात् यं यं कामनधीते तं तम तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाङ्मी भवति चतुर्थ्यामनश्रजपति स विद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्माद्यावर्णन् विद्यात् न बिभेति कदाचनेति यो दुर्वाङ्कुरैर्जति स वैश्रवणोपमो भवति यो लाजैर्ययति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साजसमिद्वीर्यति स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणान् सम्यग्राहित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद्भवति स सर्वविद्भवति य एवं वेद इत्युपनिषत् ओम सहना सह नौ भुन सह वीर मा तेजस्वीनावधीतमस्तु मां विषावहे ओम शांति शांति शांति